ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु। सर्वेभ्यो नमो नमः। अद्य अहं पंकज पाण्डेयः अलङ्कारसारमञ्जरीम् अधिकृत्य किञ्चित् व्याख्यास्यामि। अत्र अलङ्कारसारमञ्जरी तत्र प्रविष्टः शब्दः अलङ्कारशब्दः। तस्य अलङ्कार कस्य अलङ्कारः तर्हि उच्यते काव्यस्य। तत्र काव्यं किम्? तत्र अलङ्कारः अलङ्कारत्वं नाम किम्? तर्हि अलङ्कारस्य व्युत्पत्तिः क्रियते अलङ्क्रियते अनेन इति अलङ्कारः। अत्र अलङ्क्रियते अनेन इति अलङ्कारः अलङ्कारशब्दः शरीरसुषमा आधायकत्वेन हारादीनाम् इव काव्येषु अनुप्रास उपमा आदीनाम् अलङ्काराणां वाचकः। करणव्युत्पत्त्या अलङ्कारशब्दस्य हारादीनामिव अनुप्रास उपमा आदीनाम् अलङ्काराणां वाचकः। अलङ्कारशब्दस्य अन्यापि व्युत्पत्तिः वर्तते। तत्र अलङ्कृतिः अलङ्करणं वा अलङ्कारः। अनेन साक्षात् सौन्दर्यस्य बोधकः अलङ्कारशब्दः। अत्र अलङ्कारस्य कर्तारः निबन्धकर्तारः बहवः सन्ति। तत्र भरतमुनिः प्रथम आचार्य, भामह इत्यादि तथा च जगन्नाथः, विश्वनाथः, बहवः नवीनाः प्राचीनाः आचार्याः सन्ति। तत्र केचन आचार्याः रसं काव्यस्य आत्मानं स्वीकुर्वन्ति। तथा च केचन आचार्याः अलङ्कारं अलङ्कारः काव्यस्य आत्मा, अलङ्काराः काव्यस्य आत्मा इति कथयन्ति आचार्याः। तत्र यथा अलङ्कारस्य किमर्थम् का उपयोगिता, अलङ्काराणाम् उपयोगिता का इति आकाङ्क्षायां यथा भूषणं विना वनिता इत्युक्ते स्त्री शोभां न विदधाति, शोभां न प्राप्नोति, तथैव काव्यम् अलङ्कारं विना न शोभते। तदर्थमेव भामह स्वग्रन्थे काव्यादर्शे लिखति, न कान्तमपि निर्भूषं विभाति वनिताननम्। कान्तमपि निर्भूषं वनिताननं न विभाति, अर्थात वनितायाः आननं मुखं कान्तमपि कान्तियुक्तमपि मुखं निर्भूषं न विभाति। भूषणं विना तस्य कान्तायाः वनितायाः कान्तिः शोभा न भवति। अतः यथा वनितायाः कृते अलङ्काराः भूषणादि कटक अङ्गदादि उपयुक्ताः भवन्ति, तथैव काव्यस्य अलङ्काराः के ते तर्हि किमस्ति, काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते इति काव्यादर्शे उक्तं। तत्र काव्यशोभाकरान्
तस्य शोभा काव्यशोभा तस्य शोभायाः शोभां करोति इति भवति। तत्र काव्यशोभायाः करान् धर्मान् काव्यशोभां करोति धर्मान् एतादृश तत्र धर्माः काव्यशोभा काव्यस्य काव्यशोभा तस्याः अलङ्कारान् प्रचक्षते। ते के अलङ्काराः तर्हि तत्र अलङ्कारसारमञ्जर्यां लिखितं मङ्गलाचरणरूपेण शब्दार्थयोः अस्थिराः ये धर्माः शोभातिशायिनः रसादीन् उपकुर्वन्तो अलङ्कारास्तेङ्गदादिवत्। अर्थात रसादीन् उपकुर्वन्तः शब्दार्थयोः अतिशोभातिशायिनः अस्थिराः ये धर्माः ते अंगदादिवत् अलङ्काराः भवन्ति। अर्थात रसादयः के तर्हि शृङ्गारहास इत्यादि नवरसाः षड्रसाः दशरसाः एकादशरसाः इत्येष आचार्याणां मतमस्ति। रसानां मध्ये रसानाम् एक उपकुर्वन्तः उत्कर्षयन्तः शब्दार्थयोः अस्थिराः शब्दार्थयोः शोभातिशायिनः सौन्दर्य अतिशयोत्पादकाः ये धर्माः अस्थिराः धर्माः ते अंगदादिवत् केयूरादिवत् बाजुबन्ध इत्युक्ते अंगदादिवत् अलङ्काराः भवन्ति। अंगादयः देहिनां देहम् अलङ्कुर्वन्ति तथैव उपमादयः अलङ्काराः काव्यं रसान् उत्कर्षयन्ति अतः ते अलङ्काराः। इतोपि उक्तं काव्यादर्शे उपकुर्वन्ति तं शब्दम् एङ्गद्वारेण जातु चेत् हारादिवलङ्कारास्तेऽनुप्रासोपमादयः इति काव्यप्रकाशे। तथा च साहित्यदर्पणे यत् अलङ्कारसारमञ्जर्यां लिखितं शब्दार्थयोः अस्थिराः ये धर्माः शोभातिशायिनः अस्थिराः ये धर्माः रसादीन् उपकुर्वन्तः ते अलङ्कारास्तेङ्गदादिवत्। अर्थात तत्र शब्दार्थयोः अस्थिराः शब्दश्च अर्थञ्च इति शब्दार्थयोः शब्दश्च अर्थयोः शब्दार्थयोः अतिशायिनः रसादीन् मया पूर्वमे उक्तं रसादयः उपकुर्वन्तः उत्कर्षयन्तः शब्दार्थयोः शोभातिशायिनः शब्दस्य अर्थस्य च शोभातिशायिनः अतिशयेन शोभायाः अतिशायिनः अस्थिराः न स्थिरम् अस्थिरं तत्र अत्र स्त्रीलिङ्गे वर्तते अतः अस्थिराः ये पुल्लिङ्गमेव अस्ति धर्माः इत्यस्य विशेषणमस्ति अतः अस्थिराः ये धर्माः काव्यत्वव्यापकाः ये धर्माः ते अंगदादिवत् केयूरादिवत् रसादीन् ये भवन्ति ते अलङ्काराः। अत्र तथा च अलङ्कारस्त्रिधा विभज्यते। तत्र शब्दालङ्कारः अर्थालङ्कारः तथा च उभयालङ्कारः। तत्र कः शब्दालङ्कारः इति आकाङ्क्षायाम् उच्यते यत्र शब्दस्य उत्कर्षं ये अलङ्काराः पोषयन्ति ते शब्दालङ्काराः। अर्थात यत्र शब्दानाम् अधिकता
तथा च काव्यस्य यत्र शब्देन अलङ्कारः शब्दैः अलङ्क्रियते ते अलङ्काराः। अत्र तथा च यत्र अर्थस्य प्राधान्यं भवति, अर्थस्य उत्कर्षं भवति आधिक्येन तत्र अर्थालङ्कारः। तथा च यत्र शब्दस्य अर्थस्य च उभयस्य उत्कर्षः भवति, प्राधान्यं भवति, तत्र सः उभयालङ्कारः। यथा उभयालङ्कारस्य अत्र उदाहरणमस्ति पुनरुक्तवदाभासः। एक अलङ्कारः वर्तते पुनरुक्तवदाभासः, सः अलङ्कारः उभयालङ्कारः। तत्र शब्दालङ्कारः, तत्र अनुप्रासः, वक्रोक्ति इत्यादयः बहवः अलङ्काराः सन्ति, ते अलङ्कारमध्येषु आगच्छन्ति, शब्दालङ्कारे आगच्छन्ति। तथा च अर्थालङ्कारे तत्र उपमा, रूपक, अनन्वय इत्यादयः सन्ति, ते शब्द अर्थालङ्काराः। अत्र मया पूर्वमेव उक्तम् अलङ्करोति इत्यलङ्कारः। तथा च अलङ्करणम्, अलङ्कृतिः अलङ्कारः, भावप्रधान्ये प्रत्ययः, करणव्युत्पत्त्या प्रत्ययः, द्वयोः तत्र एक करणव्युत्पत्त्या यदा अलङ्कारशब्दः सिद्ध्यति तदा अलङ्कारः तत्र उपमा वयं जानीमः। उपमा तत्र अलङ्कारशब्दः शरीरसुषमा आधायकत्वेन हारादीनाम् इव काव्यशोभासम्पादकत्वेन अनुप्रासादीनां वाचकः भवति। स अलङ्कारः एकमस्ति। द्वितीयम् अलङ्कृतिः अलङ्करणं वा इति भावप्रधानं व्युत्पत्त्या निष्पन्नः अलङ्कारशब्दः शास्त्रस्य साक्षात् सौन्दर्यस्य वर्धकः अर्थः। इदमपि साधु। तत्र अग्रे वयम् अद्य अनुप्रासालङ्कारं स्वीकुर्मः। तत्र अनुप्रासालङ्कारस्य बहवः तत्र अनुप्रासालङ्कारः पञ्चविधः भवति। पञ्चविधः तत्र छेकानुप्रासः प्रथमः, वृत्त्यनुप्रासः, श्रुत्यनुप्रासः, अन्त्यनुप्रासः तथा च लाटानुप्रासः। तत्र सर्वप्रथमम् अनुप्रासविषये वयं चिन्तयामः। तत्र साहित्यदर्पणे उत कुत्र लिखितमस्ति, काव्यप्रकाशस्य बालबोधिनी टीका वर्तते। तत्र लिखितमस्ति रसादि अनुगतः प्रकृष्टः न्यासः अनुप्रासः। रसादि अनुगतः पश्चाद्गतः, रसादिभ्यः पश्चाद्गतः प्रकृष्टः न्यासः अनुप्रासः उच्यते। तत्र अनुप्रास अलङ्कारस्य लक्षणमस्ति अनुप्रासः शब्दसाम्यं वैषम्येऽपि स्वरस्य, अर्थात् स्वरस्य वैषम्येऽपि यत् शब्दसाम्यं सः अनुप्रासः। अर्थात् स्वरस्य अचः स्वरः, स्वराः अचः स्वराः इति वैयाकरणे आगतं। तत्र अचः स्वरस्य स्वरस्य अर्थात् अचः, वैषम्येऽपि असाम्येऽपि यत् शब्दसाम्यं व्यञ्जनसारूप्यं सः अनुप्रासः। अर्थात् यत्र स्वरस्य विषमतायामपि शब्दः अथवा व्यञ्जनस्य सादृश्यं तत्र अनुप्रास इति अलङ्कारः। यथा अत्र अलङ्कारसारमञ्जर्याम् उदाहरणम् अस्ति नयने तस्यैव नयने च, नयने तस्यैव नयने च। हरि ओम्। तत्र अत्र नयने नयने इति शब्दसाम्यम् अस्ति।
नयने तस्यैव नयने च। अत्र नयने एकम् अस्ति, द्वितीयं नयनं। तत्र नयने नयने इति अत्र शब्दसाम्यमस्ति, लक्षणमस्ति। अनुप्रासः शब्दसाम्यं वैषम्येऽपि स्वरस्य शब्दसाम्यम् अधुना उच्यते। नयने नयनेव इति अत्र शब्दसाम्यमस्ति। द्वितीय नयनशब्दः अत्र प्रथम नयनशब्दः नेत्रवाची, तथा च द्वितीय नयनशब्दः भाग्यवत्व गुणविशिष्टरूपतात्पर्यमात्रेण भिन्नार्थः, अतः अत्र अनुप्रासः। अत्र भाग्यवाची द्वितीयः नयनशब्दः। अत्र अनुप्रासः शब्दसाम्यम्, अत्र शब्दसाम्यता वर्तते, अतः अनुप्रासः। कथं? स्वरस्य वैषम्यम् अस्ति, नयने नयने अत्र स्वरस्य साम्यम् अस्ति, वैषम्यम् अस्ति। अत्र नयने मध्ये अन्यः शब्दः वर्तते, तथैव नयने च, अतः अत्र शब्दसाम्यम् अस्ति, अतः अनुप्रासालङ्कारः। अत्र एतावदेव उक्त्वा विरमामि। अग्रे श्वः अनुप्रासालङ्कारस्य पञ्चभेदाः सन्ति, तस्योपरि वयं चर्चां कुर्मः। अस्तु, नमो नमः।